ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे त्रयस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। तत्र एत्येधत्यूट्सु इति सूत्रं प्रचलति। तस्मिन् सूत्रे तत्र ऊठीपरतः वृद्धेः उदाहरणम् अस्माभिः आदौ साधितं। तच्च किं पृष्ठौहः इति। तत्र पृष्ठ इति उपपदपूर्वकात् वः इति धातोः णि प्रत्यये सति तत्र धातोः उपधः वृद्धौ णि इत्यस्य सर्वलोपे पृष्ठवाह इति अस्मात् शब्दात् द्वितीयाविभक्तेः बहुवचने शस् प्रत्ययः भवति। तत्र वाह ऊठ इत्यनेन सूत्रेण वाह इत्यस्य वकारस्य स्थाने ऊठ इति सम्प्रसारणं भवति। स च ठित् नाम तस्य ठकारः इति संज्ञकः ऊ तत्र अवशिष्टः भवति। अतः वाह ऊ आ ततश्च ह अस् नैव कथं पृष्ठ ऊ नाम वाह इत्यस्य व स्थाने ऊ पृष्ठ ऊ आ ह अस् तदनन्तरं पूर्वरूपं नाम ऊ आ अनयोः स्थाने ऊ इत्येव भवति। पृष्ठ ऊ ह अस् पृष्ठ ऊ हस् सस्य ऋतुविसर्गे सति पृष्ठ ऊहस् इत्यवस्थायां पृष्ठ ऊ इत्यनयोः तत्र पृष्ठ इत्यत्र विद्यमानः यः अकारः ऊह इत्यत्र च विद्यमानः यः ऊ इति तयोः आदुगुणः इत्यनेन गुणः प्राप्तः, परन्तु तत्र गुणः न भवति, परन्तु गुणं प्रबाध्य अत्र वृद्धिरेव भवति इति वृद्धिविधानेन पृष्ठौहः इति रूपम् अस्माभिः साधितम्। तत्रैव अस्माभिः केचन पूर्वपक्षाः दृष्टाः, तस्य च उत्तरपक्षत्वेन निरासः कृतः। पूर्वपक्षः तत्र पूर्वपक्षिणा भाष्ये पठितं वार्तिकमादाय आरब्धः। तत्र उक्तं यत् ऊठग्रहणानर्थक्यं सम्प्रसारणेन कृतत्वात् गुणस्तु प्रत्ययलक्षणत्वात् एजग्रहणात् वृद्धिः इति। नाम अत्र ऊठग्रहणस्य अपेक्षा एव नास्ति। अत्र सामान्येन सम्प्रसारणं भवतु, व इत्यस्थाने उ इति सम्प्रसारणं भवतु, पूर्वरूपं भवतु, पृष्ठ उह इति स्थितिः लप्स्यते। तत्र लुप्तं णि प्रत्ययम् आश्रित्य तत्र पुगन्तलघुपदगुणः भवतु। पुगन्तलघुपदगुणम् आदाय तत्र पृष्ठ ओह अस्पृष्ठ ओहस् इत्यवस्थायां वृद्धिरेचि इत्यनेन एव तत्र वृद्धिः सम्भवति। किमर्थं तत्र नाम ऊठग्रहणं कर्तव्यम् इति। तत्र वाहः ऊठ इत्यत्रापि ऊठग्रहणं नास्ति, नापेक्षितं वाहः एव सम्प्रसारणम् उच्यतां। नाम वाह इत्यस्मिन् विद्यमानः यः वकारः वर्तते तस्य सम्प्रसारणं साक्षात् उच्यतां। पश्चात् लघुपदगुणादिकं सर्वं भविष्यति, ततः अत्र वृद्धिः भविष्यति। पृष्ठौहः इति रूपं सेत्स्यति वृद्धिरेचि इत्यनेन एव। किमर्थं तत्र पृष्ठौ नाम एत्येधत्यूट्सु इत्यत्र ऊठ, वस्तुतः वाह ऊठ इत्यत्रैव ऊठ न कर्तव्यः। तत्र विद्यमानस्य ऊठः कृते
अथवा तत्र विद्यमानः यः ऊठ् तस्मिन् परतः पूर्वपरयोः वृद्ध्यर्थं पुनः एतेदध्यूट्सु इत्यत्रापि ऊठ् ग्रहणं कर्तव्यम्। अतः एतत् सर्वमपि गौरवभूतं भवति। अतः उभयत्रापि ऊठ् नापेक्षितमेव। एतेधत्योः इत्येव सूत्रं भवतु, वाह ऊठ् इत्यत्रापि ऊठ् ग्रहणं मास्तु इति पूर्वपक्षी वार्तिकमादाय तत्र प्रवृत्तः। परन्तु तस्य समाधानं तत्र उक्तं, भोः तथा नास्ति, एकत्र वा ऊठग्रहणं व्यर्थं भवति स्म चेत् अस्तु, चिन्ता नास्ति, परन्तु अत्र उभयत्रापि ऊठग्रहणं यत् कृतं वर्तते तत् अतीव तत्र विचिन्त्य कृतं वर्तते इति। तर्हि तस्य कृते उच्यते, भोः अत्र भवता पुगन्तलघुपदस्य च इत्यनेन तत्र गुणं विधाय तदनन्तरं वृद्धिः खलु उच्यते, परन्तु अत्र लघुपदगुणे कर्तव्ये पूर्वरूपम् असिद्धं भवति। पूर्वरूपं किं नाम, यदा भवान् सम्प्रसारणं कुर्वन् अस्ति व स्थाने उ, तदनन्तरं सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवान् कुर्वन् अस्ति, तद्पूर्वरूपम् एव अत्र असिद्धं वर्तते। कुतः, कथं तस्य असिद्धता इति चेत् तस्य बहिरङ्गत्वं वर्तते। बहिरङ्गत्वं कुतः वर्तते इति चेत् बह्वपेक्षत्वात् बहिरङ्गत्वं वर्तते इति चेत् तत् कथम् इति चेत् तस्य अस्माभिः सम्यक्तया बोधनं कृतं गतपाठे। तत्रोक्तं यद् बहिर्भूतशस्प्रत्ययापेक्षभसौन्यापेक्षसम्प्रसारणाश्रित पूर्वरूपं यद् वर्तते तस्य पूर्वरूपस्य तत्र बहिरङ्गत्वं भवति तत्र लघुपदगुणापेक्षया। अतः लघुपदगुणस्य दृष्टौ बहिरङ्गत्वात् तस्य असिद्धत्वं भवति। असिद्धत्वात् तस्य तत्र नाम पुगन्तलघुपदस्य च इत्यस्य शास्त्रस्य दृष्टौ तत्र लघुपदगुणः असिद्धः। तत्र पुगन्तलघुपदस्य च इति लघुपदगुणस्य दृष्टौ तत्र पूर्वरूपं सम्प्रसारणाच्च इत्यनेन यत् पूर्वरूपं क्रियते तद् असिद्धम् अस्ति, पूर्वरूपम् एव तत्र नास्ति इति। पूर्वरूपमेव यदि नास्ति तर्हि तत्र तु उ आह इत्येव स्थितिः तत्र प्राप्ता भवति। तत्र उपधायाम् आ लभ्यते, यस्तु दीर्घः वर्तते उ न लभ्यते, यस्य तत्र ओ इति गुणः कर्तव्यः। अतः अयम् अत्र क्लेशः वर्तते। अतः पुगन्तलघुपदस्य इत्यादिना पुनः वृद्धिरेचि इत्यनेन एव तत्र यदि सिद्धिं पश्यति सूत्रकारः, तर्हि न सुतरां वाहः ऊठ् इत्यनेन अत्र वाह इत्यस्य वकारस्य ऊठ् इति सम्प्रसारणं कथयति स्म, तर्हि तु न सः वाहः ऊठ् इत्यत्र ऊठः ग्रहणं करोति स्म, न च एते धत्युट्सु इत्यत्र ऊठमेव पश्यति स्म, अतः ऊठमेव पठति स्म। अतः अतीव विचिन्त्य तत्र सूत्रकारेण अत्र ऊठग्रहणं कृतं वर्तते। अतः भवता यः पक्षः उपस्थापितः सः पक्षः न युक्तः, सः पक्षः न युज्यते इति कृत्वा तस्य पक्षस्य तत्र निरासः एवं रीत्या अस्माभिः क्रियमाणः वर्तते। तस्मिन्नेव क्रमे वयम् इदानीम् अग्रे पठिष्यामः। अस्य विचारस्य व्याख्यागताः द्वित्राः पङ्क्तयः याः अवशिष्टाः वर्तन्ते ताः पङ्क्तिः आदाय वयम् अग्रे इदानीं प्रवृत्तिं कुर्मः। एवञ्च अत्सन्धिप्रकरणस्य अस्य तत्र 34 पाठः भवति आरब्धः। तत्र व्याख्यायाः अन्तिमा पङ्क्तिः अस्माभिः गतपाठे पठिता आसीत्, सा च एषा। कथं, तथा च गुणाभावे पृष्ठ उ आह इति स्थिते पूर्वरूपे पृष्ठ उः इति स्थिते आदगुणः इति गुणे ओकारे पृष्ठोहः इति स्यात् इति। एवं किल। अतः तादृशः अनिष्टः प्रयोगः पृष्ठोहः इति तु नापेक्षितः, अतः एव तत्र ऊठ् इति कर्तव्यम् इति। तर्हि ततः अग्रे कथयति, तत् अग्रे विद्यमानां पङ्क्तिं पश्यामः। अग्रे किं कथयति चेत्, सम्प्रसारणसंज्ञकस्य ऊठो विधौ तु, नाम सम्प्रसारणसंज्ञकः यः वर्तते ऊठ्,
ऊठ् इत्यस्यापि विशेषेण नाम तत्र विशेषविधिबलात् सम्प्रसारणत्वम् अस्ति। कुतः? यतः वसोः सम्प्रसारणम् इत्यतः तत्र सम्प्रसारणमित्यनुवर्तते। क्व? वाहः ऊठ् इत्यत्र। अतः तत्र कथ्यते नाम सम्प्रसारणसंज्ञकस्य नाम सम्प्रसारणसंज्ञकः वर्तते यः ऊठ्, तस्य ऊठः विधौ तु पृष्ठ ऊ आह इति स्थिते पूर्वरूपे लघुपदगुणस्य अप्रसक्ततया, अत्र तु लघुपदगुणः एव न भवति, तस्य अपेक्षा एव नास्ति, न च प्राप्तिरेव अस्ति। कुतः? यथा दीर्घः ऊकारः वर्तते, पूर्वं च गुणः कथं न भवति इति अस्माभिः उक्तमेव, असिद्धत्वात् नाम पूर्वरूपस्य असिद्धत्वात्, एवं खलु। एवञ्च अत्र इदानीं लघुपदगुणः न भवति, नाम अत्र यदि वयं आदौ ऊठ इति सम्प्रसारणं कुर्मः, तदनन्तरं पूर्वरूपं कुर्मः, ततः परं पूर्वरूपत्वेन ऊ इत्यस्य यद्रूपं तदेव अत्र पूर्वपरयोः स्थाने लभ्यते, एवं किल। अतः तत्र स एव पूर्वपरयोः स्थाने लभ्यते इति कारणात् तत्र लघुपदगुणस्य प्रसङ्गः एव नास्ति। तर्हि तेन किं? तेन अग्रे कथ्यते अप्रसक्ततया ओकारस्य अभावात्, नाम ओकारः तत्र न भवत्येव, ऊकारस्य एव सत्वात्, तत्र ऊ इत्येव लभ्यते। वृद्धिरेचि इत्यस्य अप्रसक्तेः, नाम तत्र ऊ इति अस्ति यदा परतः, तदा तु वृद्धिरेचि भवितुं नार्हति। तस्य कृते वृद्धिरेचि इत्यस्य सूत्रस्य कृते तु परतः एच् अपेक्षितः। ऊ इति दीर्घः यः वर्तते सः तु एचिनान्तर्भवति, एवं किल। एवं तर्हि ऊकारस्य एव सत्वात् वृद्धिरेचि इति अप्रसक्तेः, नाम तस्य अप्राप्तेः, नाम तस्य प्राप्तिः अत्र न भवति इति। आदुगुणः इति प्राप्ते, नाम आदुगुणः इति तत्र प्राप्नोति, अतः तस्य आदुगुणः इति प्राप्ते, नाम आदुगुणः इति यः प्राप्तः अथवा आदुगुणः इति यत् सूत्रं प्राप्तं तस्य प्राप्ते सति एते धत्यूट्सु इति वृद्धौ, नाम एतेन वृद्धिः भवति, पृष्ठौः इति सिद्ध्यति इति ऊठग्रहणम् आवश्यकं, नाम ऊठग्रहणम् अत्र नितान्तम् आवश्यकम् अस्ति एव इति वाह ऊठ् सूत्रे, नाम वाह ऊठ् इति सूत्रे समुदाहृतं वार्तिकं, यद्वार्तिकम् अस्माभिः अत्र पूर्वं चर्चितं किं तदेव। ऊठग्रहणानर्थक्यं सम्प्रसारणेन कृतत्वात् गुणस्तु प्रत्ययलक्षणत्वात् एजग्रहणात् वृद्धिः इति यद् उदाहृतं वार्तिकम् इति यत् समुदाहृतं वार्तिकं भाष्ये दूषितं, तस्य दूषणं कृतं, नाम तस्य वार्तिकस्य प्रत्याख्यानं कृतं। नाम वार्तिककारेण ऊठग्रहणं यत् खण्ड्यते तद् अत्र न युज्यते, अत्र अतीव विचिन्त्य सूत्रकारेण ऊठग्रहणं कृतम् अस्ति इति। किमर्थञ्च ऊठग्रहणं कृतं वर्तते तद् अस्माभिः विस्तरेण अत्र ज्ञातमेव। अतः तस्य वार्तिकस्य तत्र दूषणं नाम प्रत्याख्यानम् इति, नाम तत्र दोषः अस्ति इति, तस्य दूषणं कृतम् अस्ति इति। अतः इति आस्तां तावत्, नाम एतावत् भवतु, अत्र सद्यः एतावान् विचारः पर्याप्तः वर्तते। वस्तुतः एतावान् विचारः ज्ञातः यदि, अस्माभिः अवगतः यदि, तर्हि तु भाष्यस्य महान् कश्चन सिद्धान्तः अस्माकं बुद्धौ प्रविष्टः इत्येव चिन्तनीयम्। अग्रे वस्तुतः अवगन्तव्योऽपि, अत्र बहिः किमपि नास्ति, सर्वमपि सूत्रसम्बद्धमेव वर्तते। अतः यदि अत्र वयम् अवगन्तुम् अस्य अवगमनाय यदि अत्र प्रयत्नं कृतवन्तः तर्हि निश्चयेन अग्रे एतेन विचारेण सम्बद्धाः विचाराः अग्रे ये आगमिष्यन्ति तेषां विचाराणाम् अवगमनाय महदेव किञ्चन सौकर्यम् अस्माभिः प्राप्स्यते, तत्र तु नास्ति तत्र संशयः। अस्तु इति ऊठिपरतः अपि अस्माभिः उदाहरणं साधितम्। एवञ्च एति परतः उपैति, एधति परतः उपैधते, ऊठि च परतः पृष्ठौहः इति रूपम् अस्माभिः साधितम्।
समीचीनम्। इदानीम् अग्रे प्रत्युदाहरणचर्चा करिष्यते, एवं किल? तत्र पश्यन्तु, मूले पश्यन्तु। पृष्ठौ हः इत्यस्मात् अनन्तरं किं मूले लिखितं तत् पश्यन्तु। मूले पृच्छति किम्? एजाद्योः किम्? नाम एजाद्योः इति वचनं कुतः उक्तम्? एजाद्योः इति विशेषणं कयोः वर्तते? एत्येधत्योः इत्यनयोः विशेषणं वर्तते। किम्? एजाद्योः इति। तत् किमर्थं? तद्विशेषणं कुतः दत्तम् इति चेत् तद्विशेषणम् अतीव विचिन्त्य अत्र प्रदत्तं वर्तते। वस्तुतः तद्विशेषणं सूत्रकारस्य एव इष्टं, यतः तदन्तविधिः तत्र सूत्रकारेण रचितः। तदन्तविधेः अपवादविधिश्च तत्र सूत्रकारस्य व्यवहारेणैव ज्ञायते। सः अपवादविधिः अपि कः? यस्मिन् विधिस्तदादावल्ग्रहणे इति। अतः अन्या च परिभाषा यस्मिन् विधिस्तदादावल्ग्रहणे इति या च परिभाषा वर्तते, तया परिभाषया अत्र तदादिविधिद्वारा एजाद्योः इति यः अर्थः लब्धः सूत्रार्थे, तच्च एजाद्योः इति एत्येधत्योः विशेषणत्वेन यत् स्वीक्रियमाणं वर्तते तत्र प्रयोजनम् अस्ति। अतः तत्र अग्रे कथयति। आद्यं प्रथमं प्रयोजनं वर्तते उपेतः इति। नाम तत्र इण इति धातोः कृते एजादिः इण धातुः इति विशेषणं यद्दत्तं तस्य प्रयोजनं भवति उपेतः। अपि च एधति इत्यस्य कृते अपि विशेषणं दत्तम् एजादिः इत्येव भवेत् इति। तस्य प्रयोजनं भवति मा भवान् प्रेदिधत् इति। वयमादौ उपेतः इत्यस्मिन् विषये इति प्रयोजनविषये तत्र चर्चां करिष्यामः। तत्र व्याख्याता कथयति, पश्यन्तु किं कथयति। उपेति इति। वस्तुतः मूले उपेति नास्ति, मूले उपेतः अस्ति। अतः अत्र यः निर्देशः दत्तः व्याख्यात्रा उपेति इति, तत्र निर्देशः कथं दातव्यः? उपेत इति निर्देशः दातव्यः, अथवा उपेति एतावद् वा वक्तव्यम्। उपेति इति तु न युज्यते। समीचीनम्। अस्तु, अग्रे तत्र उपेतः इति यद्विशेषणं दत्तं, नैव उपेतः इति प्रत्युदाहरणं भवति। किं भवति? प्रत्युदाहरणं। तस्य प्रत्युदाहरणस्य अवगमनेन किमर्थम् एजाद्योः इति विशेषणदानं कयोः कृते? इणधातोः कृते, एधधातोः कृते। प्रकृते तु इणधातोः कृते एजादिः इति विशेषणं कुतः दत्तम् इति तस्य स्पष्टता उपेतः इत्यस्य क्रियापदस्य पठनेन अथवा एतस्य क्रियापदस्य सिद्ध्या अस्माकं स्फुटं भविष्यति। समीचीनं। कथयति, पश्यन्तु। आदौ उपेतः इत्यस्य रूपसिद्धिः कर्तव्या। प्रथमाविभक्तेः एकवचने कः प्रयोगः भवति? उपैति इति। तत्र क्रियापदं भवति एति। उप इति उपसर्गः योज्यते। एत्येधत्ति उट्सु इत्यनेन वृद्धिः भवति उपैति इति साध्यते। एवं खलु? ततः परं तत्र पश्यन्तु अग्रे किं कथयति। इणधातोः लट्, नाम उपेतः इत्यत्र कः धातुः वर्तते? इणधातुः अस्ति। लट् लकारः भवति। लट् लकारस्य स्थाने तस् इति प्रत्ययः भवति। इ तस्, किञ्च अत्र उपसर्गः अपि धातोः पूर्वं योजनीयः। उप इ तस्। अग्रे शप् प्रत्ययः आगच्छति। उप इ अ तस्। शपः लुक् भवति, अधिप्रभृतिभ्यः शपः इत्यनेन। तर्हि का स्थितिः जायते? उप इ तस्। अग्रे कथयति तत्र सार्वधातुकमपि इति तसः ङित्वात्। सार्वधातुकमपि इत्यनेन सूत्रेण यः तस् वर्तते खलु, तस्मिन् ङित्वातिदेशः क्रियते।
सः ङित् नास्ति तथापि ङित् वत् क्रियते। तस्य फलं किं? तस्य फलम् एवं नाम सः तस्य यदा ङित् सम्पद्यते तदा ङिति च इत्यस्य सूत्रस्य कृते परतः ङित् लभ्यते। अतः ङिति च इति गुणस्य निषेधं करोति। अतः इ त इत्यवस्थायां यः इ इति अस्ति खलु तस्य सार्वधातुकार्धधातुकयोः इत्यनेन गुणः न भवति। सः इ तद्वत्तेव तिष्ठति, ईवतेव तिष्ठति। अतः क्रियापदं किं भवति? इतः इति। तस्य आरम्भे किं योजितम्? उप इति उपसर्गः तस्माद् आरम्भे योजितः वर्तते। कथयति तर्हि उप इतः इत्यवस्थायां तत्र कथयति अग्रे, अत्र इणधातोः एजादित्वाभावात्, नाम इणधातुः यः वर्तते अत्र यस्य इतः इति क्रियापदं साधितम् अस्माभिः, तस्य एजादित्वाभावात् तत्र तस्मिन् परतः न वृद्धिः, नाम तस्मिन् परतः वृद्धिः न भवति इत्यर्थः। तस्मिन् परतः तत्र वृद्धेः विधानमेव तत्र न भवति इति। यदि एजादिः इति विशेषणं न दीयेत, तदादिविधिद्वारा एजाद्योः इति सूत्रार्थः नोच्येत, तर्हि इणधातोः सन्दर्भे सूत्रार्थः कथं स्यात्? तदा एवं सूत्रार्थः स्यात्, उप इति उपसर्गात् परतः क्षन्तव्यः, अकारान्तात् पदात् परतः अथवा अकारात् परतः इण इति धातुः भवति यदि, तर्हि पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति। सः इण एजादिः वा कीदृशोऽपि वा, प्रथमविभक्तेः एकवचने एति एवं रूपेण एजादिः वा, अथवा तत्र क्षन्तव्यः प्रथमपुरुषस्य एकवचने एति इति एजादिः वा, अथवा मध्यमपुरुषस्य द्विवचने इतः इति अनेजादिः वा, अथवा इकारादिः वा, सर्वस्यामपि अवस्थायां तत्र पूर्वपरयोः स्थाने वृद्धिः भवति स्म। यदि एजाद्योः इति नोच्येत तर्हि किं भवति स्म? उप इतः इत्यवस्थायामपि वृद्धिरेव भवति स्म, पूर्वपरयोः स्थाने गुणं प्रबाध्य। तथा चेत् द्विवचने अपि उपैतः इति अनिष्टः प्रयोगः भवति स्म। प्रयोगः तु कः अपेक्षितः? उपेतः इत्येव प्रयोगः तत्र अपेक्षितः। तर्हि किं कर्तव्यं? तर्हि इणधातुः परतः अपेक्षितः, परन्तु कीदृशः अपेक्षितः? एजादिः एव अपेक्षितः। एवं रीत्या तत्र सूत्रार्थः कर्तव्यः इत्यर्थः। एवं खलु? अत्र तु द्विवचने धातोः गुणः एव न भवति, ङिति च इति निषेधकारणात्। अतः अत्र यः धातोः इ इति अस्ति सः इ इति रूपेण एव तिष्ठति, तस्य स्थाने ए इति नागच्छति। अतः उप इतः इत्यत्र इणधातुः यः वर्तते सः एजादिः न सम्पद्यते इति कृत्वा एत्येधत्यूट्सु इत्यनेन तत्र वृद्धिः भवितुं नार्हति, अपि तु आदगुणः इत्यनेन केवलः गुणः एव भवति। अतः उपेतः इति रूपं भवति। अतः तत्र इण इत्यस्य कृते विशेषणं दत्तं, नाम एषः धातुः यदा एजादिः भवति तदा एव अत्र अकार एकारयोः अथवा यः कोऽपि एच्, तत्र इणधातोः ए इत्येव एच् लभ्यते, ओकारस्तु न लभ्यते असम्भवात्। अतः पूर्वपरयोः स्थाने अत्र वृद्धिः एव भवति, न तु अन्यः कश्चन वर्णः तत्र भवति इत्यर्थः। समीचीनम् इति एकं प्रयोजनं वर्तते एजाद्योः इत्यस्य विशेषणस्य। नाम एजाद्योः इत्यत्र द्विवचनम् अस्ति खलु, तत्र अस्य पदस्य सम्बन्धः इण इत्यनेन सह अपि वर्तते, एध इत्यनेन सह अपि वर्तते। अतः एव तत्र सूत्रार्थे उच्यते एत्येधत्योः एजाद्योः, तत्र एति अर्थात् इणगतौ धातुः, एधति अर्थात् एधवृद्धौ इति धातुः इति पूर्वम् उक्तम् एव अस्ति। समीचीनम्।
एवञ्च अत्र गुणः एव भवति इति एकं प्रयोजनम् एजाद्योः इत्यस्य विशेषणस्य। इदानीम् अस्माभिः द्वितीयं प्रयोजनम् अस्य विशेषणस्य द्रष्टव्यम् अस्ति। तत्र उदाह्रियते मा भवान् प्रेदिधत् इत्यस्य उदाहरणम्। अस्माभिः अत्र उदाहरणं साधनीयं प्रेदिधत् इति। ततः परम् अत्र इदं कथं प्रयोजनं भवति इत्यपि विषयः अस्माकं स्पष्टतां यास्यति। तत्र प्रेदिधत् इति यत् उदाहरणमस्ति खलु, तत्र तद् उदाहरणं उपसर्गपूर्वकस्य एधवृद्धौ इति धातोः उदाहरणम् अस्ति। इदानीम् एधधातोः सूत्रे एजाद्योः इति विशेषणं यद्दत्तं तद्विशेषणं किमर्थं दत्तम् इति एतं विषयं वयं तावत्पर्यन्तम् अवगन्तुं न शक्नुमः यावत्पर्यन्तं प्रेदिधत् अथवा तत्र इदिधत् प्र इति उपसर्गेण सह इदिधत् इति प्रयोगम् इति क्रियापदं योजयामः यदि, ततः तत्र गुणः भवति, प्रेदिधत् इति रूपं सिद्धं भवति। परन्तु वयं यावत्पर्यन्तं समग्रस्यापि प्रेदिधत् इत्यस्य रूपसिद्धिं न जानीमः तावत्पर्यन्तम् एधधातुः यः स्वाभाव्येन एव तत्र मूलावस्थायाम् एव धातुपाठे मूलतः उपदेशः यः एध इति धातोः कृतः, सः एजादित्वेन एव सः उपदेशः कृतः वर्तते। यतः एधवृद्धौ इति धातुः यः धातुपाठे पठितः तस्य तु स्वाभाव्येन एव, नाम प्रकृत्या एव आदौ एच् अस्ति एव खलु। अतः यः पूर्वमेव उत्पत्तेः आरम्भादेव यः एजादिः अस्ति सः एजादिपरतः यदा भवति तदा वृद्धिः भवति इति वचनस्य का अपेक्षा इति चेत् सत्यम् अङ्गीकुर्मः, एध् इति धातुः एजादिः एव अस्ति, तथापि तस्य कृते एच् इति एजादिः इति विशेषणम् आवश्यकं। किमर्थम् आवश्यकं तद् इदानीम् इदिधत् अथवा प्रेदिधत् इति प्रयोगस्य साधनानन्तरं ज्ञास्यते। नाम ततः अपि पूर्वं बुद्धौ एतत् स्थापनीयं यत् एध् इति धातुः भवेत् नाम एजादिः धातुपाठे मूलावस्थायां, परन्तु क्वचित् कस्याञ्चित् स्थितौ एषः अस्य एजादित्वम् अपि तत्र न तिष्ठति, एजादित्वस्य अस्य तत्र नाशः भवति केषुचित् उदाहरणेषु। तर्हि तानि कानि उदाहरणानि सन्ति? तेषु एव उदाहरणेषु एकम् उदाहरणम् अत्र अस्माभिः साधयिष्यते, प्रेदिधत् इति। अतः सम्यक्तया एदिधत् अथवा प्रेदिधत्, एदिधत् इति तु न भवति, इदिधत्, तत्र प्र उपसर्गः योजितः यदि, प्रेदिधत्, अतः सम्यक्तयापि प्रेदिधत् इत्यस्य रूपस्य प्रक्रियायाः एकमेकमपि सोपानम् अस्माभिः टिप्पणीपुस्तिकायां लेखनीयम् अथवा बुद्धौ लेखनीयम्। ततः परमेव एधति इत्यस्य कृते एजादिः इति विशेषणं कुतः प्रदत्तम् इत्यस्य विषयस्य स्पष्टता भविष्यति। समीचीनम्। तत्र उच्यते अग्रे रूपसिद्धिः आदौ साधनीया अस्माभिः। व्याख्याता कथयति मा भवान् प्रेदिधत् इति। एध धातुः भवति। कः धातुः? वृद्ध्यर्थकः एध इति धातुः, एधवृद्धौ। समीचीनं। ततः णिच्, अस्य णिजन्तः प्रयोगः अस्माभिः साधनीयः अस्ति। समीचीनम्। एध धातोः
तदेव हेतुमति च इति अग्रे सूत्रं पठिष्यते अस्माभिः, तेन णिच् भवति। का स्थितिः? एध णिच्। णिचः किम् अवशिष्यते? इ इत्येव। एध इ। समीचीनं। तत्र ण्यन्तस्य धातुसंज्ञा भवति केन? सनाद्यन्ता धातवः। यथा सनादयः इति केचन प्रत्ययाः वर्तन्ते, तेषु णिच् अपि अन्तर्भवति। अतः तत्र धातुः सिद्धः भवति एधि इति। अतः एधधातोः णिच्। वयं लुङ्लकारस्य क्रियापदं साधयन्तः स्मः। अतः एधि इति नाम णिजन्तः यः धातुः सम्पन्नः अस्माकं सविधे सनादिः धातुः, तस्मात् णिजन्तात् धातोः लुङ् प्रत्ययः अथवा लुङ्लकारः। का स्थितिः जायते? एधि लु। एधि लुङ्। लुङः ल अवशिष्यते। एधि ल। तत्र ल इत्यस्य स्थाने तिपादेशः क्रियते। तिप् इति आदेशः क्रियते। एधि ति। समीचीनम्। अग्रे कथयति इतश्च इति इकारलोपः। ङिन्लकाराः ये भवन्ति तेषु यः इकारः श्रूयते तस्य लोपः भवति। नाम प्रत्ययस्थः यः इकारः श्रूयते तस्य लोपः भवति। तिङ् प्रत्ययाः ये भवन्ति तेषु यः इकारः भवति तस्य लोपः भवति। अतः इतश्च इत्यनेन तत्र तिप् इत्यत्र यः ति इति अस्ति तस्य इकारस्य लोपः भविष्यति। किम् अवशिष्यते? लोपः भवति। किम् अवशिष्यते? त इत्येव अवशिष्यते। का स्थितिः? एधि त। समीचीनम्। ततः णिश्रीदुस्रुभ्यः कर्तरि चङ् इति एकं सूत्रं। तेन सूत्रेण अत्र मध्ये चङ् इति विकरणप्रत्ययः भवति। वस्तुतः ततः अपि पूर्वं लुङि चिलि प्रत्ययः अत्र प्राप्तः भवति। केन सूत्रेण? चिलि लुङि। परन्तु चिलेः अपि स्थाने अत्र चङ् इति भवति। चिलेश्चङ् भवति। केन सूत्रेण? णिश्रीदुस्रुभ्यः कर्तरि चङ्। का स्थितिः जायते? आहत्य का स्थितिः लब्धा? एधि अ त। एधि अ त। समीचीनं। तदनन्तरं तत्र अग्रे उच्यते णौ चङ्ग्युपधाया ह्रस्वः इति। णौ चङ्ग्युपधायाः ह्रस्वः इति किं कथयति? नाम चङ् परे णौ तत्र यः धातुः वर्तते तस्य धातोः उपधायाः ह्रस्वः भवति इति उच्यते। केन? णौ चङ्ग्युपधायाः ह्रस्वः इत्यनेन। तर्हि अत्र चङ् परतः अस्ति। नाम तादृशः णिच् एधि इति मूलधातोः तादृशः णिच् परतः अस्ति यस्मात् परतः चङ् अस्ति। अतः एतेन किं क्रियते? मूलः यः धातुः अत्र वर्तते, नाम यस्मात् अस्माभिः णिच् कृतः, यस्मात् अस्माभिः णिजन्तः सनादिः धातुः साधितः, सः कः अस्ति? एध्। तस्माच्च परतः तादृशः णिच् वर्तते यस्मादपि परतः चङ् अस्ति। अतः तादृशः धातुः यस्मात् धातोः परतः णिच् चङ् परकः भवति यदि, नाम णिचः परः अपि चङ् यदि भवति तर्हि तस्य धातोः उपधा यः वर्तते तस्य ह्रस्वः भवति। समीचीनम्। अस्तु, तर्हि एधधातोः परतः यद्यदपेक्षितं तत् सर्वम् अस्ति। एधयः मूलधातुः, तस्य उपधावर्णः कः एध इत्यस्य इति चेत् अलोन्त्यात् पूर्व उपधा इत्यनेन वयं जानीमः यत् धकारात् पूर्वं यः ए इति वर्णः अस्ति सः उपधासंज्ञकः अस्ति। अतः तस्य ए इत्यस्य ह्रस्वः भवति। समीचीनम्। स च ह्रस्वः एच् इघ्रस्वादेशे इत्यनेन सूत्रेण इति परिभाषा एव काचित् वर्तते, तद् अग्रे पठिष्यते। इत्यनेन सूत्रेण ए इत्यस्य स्थाने इ इति ह्रस्वः भवति। यद्यपि एचां ह्रस्वाः न भवन्ति इति अस्माभिः संज्ञाप्रकरणे विस्तरेण पठितं,
तथापि शास्त्रप्रक्रियायाः निर्वाहे क्वचित् तत्र एचाम् अपि ह्रस्वः उच्यते। परन्तु तद् शास्त्रे एव न तु लोके। यथा एचिघ्रस्वादेशे इत्यनेन नाम एचां यदा ह्रस्वादेशः कर्तव्यः तर्हि तेषां ह्रस्वादेशत्वेन इकः भवन्ति। नाम एकारस्य स्थाने इ, ओकारस्य स्थाने च उ इति ह्रस्वः भवति। अतः अत्रापि णौचङ्ग्युपधाया ह्रस्वः इत्यनेन एध इत्यत्र विद्यमानः यः ए इति उपधावर्णः तस्य उपधावर्णस्य ह्रस्वः क्रियते। समीचीनं। किं लभ्यते तत्र अस्माकं सविधे लभ्यते इ, ततश्च ध इ, द्वितीयः इ णिचः इ अस्ति, अर्थात् इधि इति लभ्यते। किं लभ्यते? इधि अ अर्थात् चङः अ यः अवशिष्टः, चङः चकारस्य इति संज्ञा भवति, ङकारस्यापि इति संज्ञा भवति, अतः अ अवशिष्यते। समीचीनम्। अतः इधि अ त इति लभ्यते। समीचीनम्। अग्रे कथयति चङि इति अजादेर्द्वितीयस्य धि इत्यस्य द्वित्वम्। नाम चङि परतः यः अत्र धि इति लब्धः खलु अस्माकं पूर्वं धकारः इकारश्च इधि इति लब्धः खलु, तत्र इधि इत्यस्य यः द्वितीयः समुदायः वर्तते अच् सहितः सः कः? धि इति अस्ति, तस्य द्वित्वं भवति। समीचीनं। केन? चङि इत्यनेन। एषा सर्वापि प्रक्रिया ससूत्रार्थावगमनपूर्वकम् अस्माभिः अग्रिमेषु प्रकरणेषु विस्तरेण पठिष्यते। परन्तु अत्र मया यावच्छक्यं सूक्ष्मतया किमर्थम् एषा प्रक्रिया उच्यमाना वर्तते, तत्र लाभः कः? अत्रत्यः प्रथमः लाभः, अत्रत्यः विचारः पूर्णतया अवगतः भविष्यति। द्वितीयः लाभः कः? तत्र अग्रे अग्रे यदि क्वचित् एतादृशी रूपसिद्धिः क्वचित् आगमिष्यति यदि, तर्हि तस्याः अवगमनं झटिति भविष्यति। किञ्च ण्यन्तप्रक्रियां यदा वयं कौमुद्यां पठिष्यामः तस्याः प्रक्रियायाः पठनवेलायाम् इतोपि पूर्णतया स्पष्टता भविष्यति। भवतु। तर्हि धि इत्यस्य द्वित्वं का स्थितिः जाता? इ धि धि अ त। समीचीनम्। अभ्यासे चर्चा इत्यनेन जष्ट्वं, नाम प्रथमः यः धि इति अस्ति खलु, तत्र विद्यमानः यः धकारः तस्य जष्ट्वेन दकारः आगच्छति। तर्हि का स्थितिः जायते? इ दि धि अ त। समीचीनं। तदनन्तरम् अत्र एकं कार्यं कर्तव्यं, यच्च व्याख्यात्रा नोक्तं, यद्यपि तदपि वक्तव्यम्, अतीव मुख्यं कार्यं वर्तते। णेरणिटि इत्यनेन सूत्रेण तत्र धि इति यः वर्तते खलु, तत्र णिच् यः वर्तते खलु, तस्य लोपः क्रियते। सः तत्र न तिष्ठति, तस्य लोपः भवति। तर्हि किम् अवशिष्यते? इ दि ध अ त। किं जातम्? इदिधत्। का स्थितिः लब्धा? इदिधत्। समीचीनम्। अत्र वयं पश्यन्तः स्मः यत् कथम् एध इति धातुः आसीत्, तस्य एकारस्य इ इति रूपेण इदानीं स्वरूपं दृश्यमानं वर्तते प्रक्रियावैचित्र्यात्। समीचीनम्। इदानीं लुङ्लकारः खलु, लुङ्लकारे तु अडागमः अपि भवति, एवं वा न वा? यथा तत्र भूधातोः लुङ्लकारे किं रूपं भवति? अभूत्। तर्हि तत्र अ इति श्रूयते खलु, तत्र लुङ्लकारे अडागमः भवति। यदि धातुः अजादिः भवति तर्हि आडागमः भवति। केन? आडजादीनाम्। अडागमः केन भवति? लुङ् लिङ् लङ् षोडुदात्तः इत्यनेन भवति। आडागमः केन भवति? आडजादीनाम् इत्यनेन भवति, यदि सः धातुः अजादिः भवति। इदानीम् अत्र अजादिः धातुः अस्ति, तत्र एध इति वा भवतु, एध इत्यस्य एकारस्य ह्रस्वविधानानन्तरम् इ इति वा लब्धः भवतु, क्व इदिधत् इति णिजन्ते प्रयोगे। तर्हि अत्र किं भवति चेत् आडागमः यः भवति सः न भवति। कुतः न भवति? तत् अग्रे कथयति। किं? नमाङ् योगे इति सूत्रमेव अग्रे एकं पठिष्यते। नाम यस्मिन् वाक्ये माङ् योगः कृतः वर्तते, माङ् इति
एकः निपातः वर्तते अथवा एकम् अव्ययं वर्तते। कीदृशम् अव्ययमिति चेत् निषेधवाचकम् अव्ययं भवति। तस्य ङकारस्य इतसंज्ञा भवति, मा इत्येव तत्र अवशिष्यते। समीचीनं। तर्हि वाक्ये यदि माङ्योगः कृतः भवति अर्थात् माङ् इत्यनेन वाक्ये योगः भवति यदि, अथवा माङ् इत्यस्य योगः वाक्ये भवति यदि, तर्हि तस्मिन् वाक्ये तत्र अजादेः धातोः अडागमः आडागमः वा न भवति। माङ् योगे अडाटौ नस्तः इति तस्य सूत्रार्थः अस्माभिः तत्र तिङन्ताधिकारे पठिष्यते। समीचीनम्। अतः आटः अभावः तत्र एतेन उच्यते। अतः अत्र पश्यन्तु, वाक्ये माङः योगः अस्ति एव। मूले वाक्यं प्रत्युदाहरणं सर्वं पठन्तु कथम् अस्ति। मा भवान् प्रेदिधत् इति। अत्र माङयोगः कृतः वर्तते, अतः आडागमः न भवति। इदिधत् इति लुङ्लकारे आडागमः न भवति, इदिधत् इति तथैव तिष्ठति। समीचीनं। तत्र कथयति अग्रे, भवच्छब्दयोगात् प्रथमपुरुषः, नाम तत्र भवान् इत्यपि स्पष्टतार्थम् उक्तं वर्तते। सः तत्र प्रथमपुरुषस्थः वर्तते, अतः तद्योगात् तत्र प्रथमपुरुषस्य प्रयोगः भवति। समीचीनं। नाम इदिधत् इति प्रथमपुरुषस्य एकवचनस्य क्रियापदम् अस्ति इत्यर्थः। एवं खलु। अतः तत्र एतदर्थं, नाम प्रथमपुरुषस्य एकवचनमिदम् अस्ति इति ज्ञापनाय तत्र भवान् इति योजितं वाक्य, तावदेव। तस्य भिन्नं प्रयोजनं किमपि नास्ति। अग्रे पश्यन्तु। तच्च तिङन्ताधिकारे स्पष्टीभविष्यति। नाम माङः योगे एवमेव रीत्या तत्र अडाटौ न भवतः, भवच्छब्दश्च अत्र प्रथमपुरुषज्ञापकः भवति इति एतादृशानि अन्यानि अपि उदाहरणानि वयं तत्र तिङन्ताधिकारे पठिष्यामः। अर्थात् तत्र भुवादिगणाः ये पठिष्यन्ते तेषु ज्ञास्यते इति तत्र स्पष्टीकुर्वन् अस्ति व्याख्याता। अग्रे किं कथयति पश्यन्तु। प्र इदिधत् इति स्थिते, नाम प्र इति उपसर्गं योजयामः इदिधत् इत्यस्मात् पूर्वं। तर्हि प्र इदिधत् इति स्थिते एते धत्योः इति न वृद्धिः। कुतः? एधधातोः अजादित्वाभावात् इति। तत्र एजादित्वविशेषणाभावे तु इहापि वृद्धिः स्यात् इति। समीचीनं। नाम अत्र यदि सूत्रे एजाद्योः इति विशेषणम् एते धत्योः इत्यस्य कृते न दीयेत, तर्हि अयम् एधधातुः एवं तत्र णिजन्तप्रयोगे सति यत्र ह्रस्वादिविधानद्वारा एजादित्वम् एव न लभते, अथवा तस्य एजादित्वम् एव नष्टं भवति, इकारादित्वं यत्र लभ्यते, तत्र तादृश अनेजादौ एधधातौ परतः अपि अकारस्य एजधातोः इकारस्य च मध्ये तत्र वृद्धिरेकादेशः स्यात्। तेन किं स्यात्? तेन प्रेदिधत् इति प्रयोगः न स्यात्, अपि तु प्रैदिधत् इति गुणं प्रबाध्य तत्र वृद्धिः स्यात्। प्रैदिधत् इति उपैदथे इति यथा लट्लकारे रूपं साधितं तद्वत् अत्रापि प्रैदिधत् इति अनिष्टः प्रयोगः स्यात्। सः न भवतु एतदर्थमेव अतीव विचिन्त्य तत्र एजाद्योः इति तदन्तविधिद्वारा तादृशः अर्थः तत्र अस्माभिः प्राप्तः वर्तते। एजादिः इति यदा तु विशेषणं दत्तं, तदा एजादिः यदा एधधातुः भवति, तदा तादृश एजादौ एध इति धातौ परतः एव तत्र वृद्धिः भवति, नान्यथा। यथा उपैधते इत्यत्र अस्माभिः दृष्टमेव। अत्र तु न भवति। कुतः? यतः इदिधत् इति एजादिः धातुः नास्ति इति कृत्वा। समीचीनं। तदेव अग्रे कथयति। तत्र एजादित्वविशेषणाभावे तु इहापि वृद्धिः स्यात्। नाम अत्रापि अन्यथा वृद्धिः स्यात्, या तु नापेक्षिता। अतः एव तत्र एजाद्योः इति विशेषणं दत्तम् इत्यर्थः।
समीचीनम्। एतावता सर्वोऽपि विचारः समाप्तः भवति, नाम एजाद्योः इति किम्। इतः परं केचन विचाराः इतोपि उच्यन्ते, तेऽपि अस्माभिः श्रोतव्याः। यथाशक्ति यथा सामर्थ्यम् अवगन्तुं प्रयासः कर्तव्यः। किं कथयति तत् पश्यन्तु। न च णौचङि अर्थात् णौचङ्ग्युपधाया ह्रस्वः इति यदुपरि पठितं तत् न च णौचङि इति एकारस्य ह्रस्वेन इकारे सति न अयम् एधधातुः इति वाच्यं। नाम भोः, अधुना तु एषः एधधातुरेव नास्ति, अतः एषः तु इदानीम् अस्य एधधातुत्वं तु समाप्तम्। अतः किमर्थं तत्र साक्षादेव दृष्ट्वा ज्ञायते, नाम अयम् एधधातुः नास्ति। एधधातुः तु तदैव यदा तत्र एकारः श्रूयते, अतः एधधातुः तु अत्र अयं नास्ति एव, अस्य तु इकाररूपेण परिवर्तनं जातम्। अतः एतेन एव तत्र वृद्धिः निवृत्ता भवति खलु, एवं खलु। अतः किमर्थम् एतस्य कृते तत्र एजाद्योः इति विशेषणं दातव्यम् एधधातोः कृते, व्यर्थं खलु, वा न वा। तर्हि तत्र उच्यते नौचङ्ग्युपधायाः इति एकारस्य ह्रस्वेन इकारस्य नायम् एधधातुः इति वाच्यम् इति न वक्तव्यं। कुतः न वक्तव्यम्? अग्रे उच्यते एकदेशविकृतस्य अनन्यत्वात् इति कश्चन न्यायः प्रसिद्धः। शब्दाधिकारे वयं तत्र जरायाः जरसन्न्यतरस्याम् इति सूत्रपठनवेलायाम् एकदेशविकृतमनन्यवत् इति परिभाषां पृथक्तया एव पठिष्यामः। तस्याः अत्र अर्थः उच्यते, सामान्येन उच्यते, सरलः वर्तते। परिभाषायाः अपि अर्थकर्थनात् पूर्वम् अहं लौकिकं दृष्टान्तम् अत्र ददामि एकम्। प्रसिद्धः सः दृष्टान्तः वैयाकरणैः अथवा तत्तच्छास्त्रकारैः दीयते। किं, कः सः दृष्टान्तः इति चेत् छिन्नपुच्छे शुनि श्वत्वव्यवहारस्तु गम्यते एव। अवगतं किल? नाम तादृशः श्वा नाम शुनकः, यस्य पुच्छः केनापि तत्र कर्तितः अथवा केनचन कारणेन तस्य पुच्छः कर्तितः अभूत्, तर्हि तस्य शुनकस्य यदि पुच्छः नास्ति तथापि सः शुनकः शुनकः इत्येव खलु व्यवह्रियते, अयं शुनकः इत्येव खलु व्यवह्रियते। तस्य पुच्छः नास्ति इति कृत्वा अयं गजः अथवा अयम् अश्वः अथवा अयम् अजः इति तु नोच्यते खलु, अथवा अयं मानवः इति तु नोच्यते खलु। न, तस्य एकम् अङ्गं विकृतं चेत्, विकृतिं प्राप्तवत् चेत् अपि तस्य शुनकः इत्येव खलु व्यवहारः। स एव अर्थः अस्य कस्य, एकदेशविकृतस्य अनन्यवत्। नाम शुनकस्य एकदेशः यदि विकृतः तर्हि तस्य विकृतस्य अनन्यवत्वं न भवति। न अन्यवत् अनन्यवत्, नाम सः अन्यवत्, नाम अश्व मृग अज हस्ति इत्यादिवत् न भवति सः, परन्तु सः यथा अस्ति तथैव तेनैव तस्य व्यवहारः भवति। सः शुनकश्चेत् शुनकः एव। एवं मानवः अपि, मानवस्य पादः यदि भग्नः भवति, हस्तः एव यदि गच्छति केनचन तत्र दुर्घटनाविशेषकारणेन यदि एवं भवति तर्हि सः मनुष्यः इत्येव उच्यते खलु, सः वानरः इति तु न उच्यते खलु। अतः अत्रापि तथैव एध इति धातोः एकदेशः विकृतः ईरूपेण परिवृत्तः यदि, तर्हि सः एधधातुः न इति वक्तुं न शक्यते भोः। सः एधधातुः एव। कुतः? तत्र न्यायः अस्ति, लौकिकः न्यायः शास्त्रे अपि क्वचित् प्रवर्तते। यथा लोके छिन्नपुच्छे शुनि श्वत्वस्य एव व्यवहारः भवति, न तु गजत्वस्य व्यवहारः इत्येवम्। अत्रापि विकृतदेशे एकारे सति यः इकारः लब्धः वर्तते, तत्र एधधातोः एकारस्य ईरूपेण या विकृतिः जाता वर्तते, अतः तां विकृतिं दृष्ट्वा एषः धातुः एधधातुः नास्ति इति वयं वक्तुं न शक्नुमः। सः एधधातुः एव। अतः यदि तस्य कृते एजाद्योः इति विशेषणं न दीयेत तर्हि इकारादिः सन्नेषः धातुः तत्र
अत्र वृद्धिं प्रापयेत्। प्रैदिधत् इति णन्तः प्रयोगः, मा भवान् प्रैदिधत् इति णन्तः अनिष्टः प्रयोगः स्यात्, सः न स्यात् इति कृत्वा अत्र एजाद्योः इत्युच्यते। समीचीनम्। अपि च अत्र स्मरन्तु, यदा तु माङः योगः न भवति तदा तु आडागमः भवितुमर्हति। समीचीनं। तदा प्र आ इदिधत् आटश्च इत्यनेन वृद्धिः भविष्यति। प्र ऐदिधत् पुनः प्र ऐदिधत् इत्यनयोः मध्ये पुनः वृद्धिः भविष्यति। प्रैदिधत् इत्येव रूपं भवति। परन्तु माङः योगे एव अयं विचारः। माङः योगे सति तु तत्र आडागमः न भवति इति। समीचीनम्। अग्रे एतत् सम्बद्धाः अन्येपि विचाराः सन्ति। कथयति, अत्र माङं विहाय प्रेदिधत् इति न प्रत्युदाहरणं। तदेव यद् मया अधुनैव अन्तिमायां पङ्क्तौ यदुक्तं तदेव अग्रे उच्यमानम् अस्ति। नाम माङं विहाय प्रेदिधत् इति न प्रत्युदाहरणम्। एवं किल? नाम वाक्ये माङ् एव नास्ति। यदि माङ् नाम मा इति निषेधवाचकम् अव्ययम् एव यदि नास्ति तर्हि प्रेदिधत् इति प्रत्युदाहरणं न भवति। एतावता अस्माभिः यत् साधितं तत् प्रत्युदाहरणं खलु। प्रत्युदाहरणम् आदाय सूत्रस्य इतोपि सूक्ष्मतया चिन्तनम् अस्माभिः कृतं खलु, वा न वा? तर्हि अत्र प्रेदिधत् इति यद् वर्तते तद् वस्तुतः माङं विहाय यदि कथयामः तर्हि प्रेदिधत् इति उदाहरणमेव न सम्भवति। कुतः? तत् कथयति अग्रे। तथा सति आडजादीनाम् इति आडागमे आटश्च इति वृद्धौ प्र ऐदिधत् इति स्यात्। समीचीनं। तत्र एधतेः एजादित्वात् वृद्धिः इष्टैव, अतः तत्र तु प्रैदिधत् इत्येव प्रयोगः भवति। समीचीनं। तत्र आटः कारणात् वृद्धिः लभ्यते। आडागमः भवति आडजादीनाम् इत्यनेन, ततः आटश्च इत्यनेन आ इदिधत् अनयोः मध्ये वृद्धिः भवति। वृद्धेः अनन्तरं तत्र तस्य एजादित्वं सम्पन्नं भवति। ततः प्र ऐदिधत् इत्यवस्थायां तु वृद्धिरेचि इत्यनेन वृद्धिः भवितुम् अर्हति, नास्ति क्लेशः। अतः प्रैदिधत् इति माङं विहाय यदि वाक्यम् उपयुज्यते तत्र अयं प्रयोगः भवति। भोः भोः सैनिक प्रैदिधत् प्रैदिधत्, अर्थात् तत्र वृद्धिं कारय णिजन्तः प्रयोगः अस्ति एषः। नाम अस्माकं देशस्य यशसः अथवा स्वस्य वीर्यस्य वृद्धिं कारय इति। मा भवान् प्रेदिधत् अर्थात् भवान् अग्रे आत्मानं मा वर्धयतु इत्यर्थः। मा एधयतु इति वा अर्थः। तत्र माङः उपयोगे सति तत्र प्रेदिधत् इति यः लुङ्लकारः भवति सः लुङ्लकारः सर्वलकारापवादः भवति। तदपि अस्माभिः तिङन्ते पठिष्यते। नाम तत्र माङः योगे यः लुङ् उपयुज्यते सः लुङ् केवलभूतार्थमेव आवहति इति नास्ति। सः सर्वस्यापि लकारस्य अर्थं प्रसङ्गानुरोधेन वक्तुं समर्थः भवति इत्यपि वयं तिङन्ताधिकारे पठिष्यामः। आम्, माङं विहाय यदि प्रैदिधत् इति कथयामः तर्हि तु तत्र भूतस्य एव अर्थः गम्यते। मा तत्र भो सैनिक प्रैदिधत् नाम तर्हि भूतलकारस्य एव तत्र अर्थः अस्ति। नाम त्वं तस्मिन् काले तत्र वर्धनं कारितवान् इति। कस्य वर्धनं कारितवान् तत्तु सर्वं प्रसङ्गानुरोधेन तत्र अर्थः ज्ञातव्यः अथवा प्रसङ्गानुरोधेन तत्र अर्थस्पष्टता कर्तव्या भवतु। अतः एव उक्तवान्, किम् उक्तवान्, तत्र एधतेः एजादित्वात् वृद्धिः इष्टैव, नाम वृद्धिः तत्र अपेक्षिता एव अस्ति इति। अग्रे कथयति, भवच्छब्दस्तु चिन्त्यप्रयोजनः इति। नाम भवच्छब्दः यः मध्ये अत्र उपयुज्यते किल, तस्य प्रयोजनं तु चिन्तनीयम् एव अस्ति। नाम तत्र किमर्थं भवच्छब्दः तत्र प्रयुज्यते? यद्यपि पूर्वं
सामान्येन एकं प्रयोजनम् उक्तं किं नाम भवच्छब्दः प्रयुक्तः इति कारणात् प्रथमपुरुषस्य एकवचनस्य इदं क्रियापदं भवति इति स्पष्टता जायते। परन्तु भवच्छब्दः यदि नापि प्रयुक्तः तत्र सूत्रे क्षन्तव्यः वाक्ये भवच्छब्दः यदि नापि प्रयुक्तः मा प्रेदि धत् इत्येव यदि उच्येत तर्हि अपि इदि धत् इति प्रयोगः तु साधयितुं शक्यते एव खलु। यतः स्पष्टता जायते एव अत्र नाम प्रथमपुरुषः अस्ति एकवचनं च वर्तते णिजन्तः प्रयोगश्च एष वर्तते अतः कथितवान् किं चिन्त्यप्रयोजनः नाम तत्र प्रयोजनम् अस्ति वा न वा एतस्य इति तु चिन्तनीयं चिन्त्यं प्रयोजनं यस्य सः चिन्त्यप्रयोजनः कः भवच्छब्दः यश्च वाक्ये उक्तः नाम तत्र विशेषेण सद्यः किमपि प्रयोजनम् अत्र न दृश्यते स्पष्टतार्थमेव इत्येव वक्तव्यम् इति व्याख्यातुः अभिप्रायः विशेषेण प्रयोजनं नास्ति इति समीचीनम् इति एतत् प्रत्युदाहरणद्वयेन अस्माकम् इतोपि दार्ढ्यं तत्र भवति विचारे अथवा एतेधत्यूट्सु इति सूत्रम् इतोपि अस्माकं स्पष्टतया अवगतं भवति। अधुना अग्रे कश्चन विशिष्टः विचारः उच्यमानः वर्तते। अपि च अग्रे यः विचारः इदानीं वक्ष्यते तेन विचारेण ग्रन्थकारेण अस्माकं तर्कशक्तेः अपि विकासः कार्यमाणः वर्तते अथवा क्रियमाणः वर्तते। नाम एवं रीत्यापि अस्माभिः विचाराः कर्तव्याः। विशेषेण तत्र काव्ये कविभिः ये प्रयोगाः कृताः भवन्ति खलु तेषां प्रयोगाणां साधुत्वम् असाधुत्वं च विचारयितुम् अस्माभिः एवं विधरीत्या तत्र प्रवर्तना कर्तव्या भवति। बहुविधरीत्या चिन्तनानि कर्तव्यानि भवन्ति। तेषु एव तत्र कस्यचित् प्रयोगस्य साधुत्वस्य अथवा असाधुत्वस्य विषये अत्र अग्रे चर्चा क्रियमाणा अस्ति। समीचीनं। तर्हि सा एषा का चर्चा तस्याः चर्चायाः अवतरणिकावगमनपूर्वकम् अस्माभिः अधुना प्रवर्तनीयम्। अग्रे कथयति ननु आइहि अस्य विचारस्य आरम्भादपि पूर्वम् अहमत्र कथयामि। अस्माभिः प्रयोगः साधनीयः अस्ति अवेहि। कः प्रयोगः? अवेहि। अवैः इति प्रयोगस्तु असाधुः। प्रयोगः अवेहि इत्येव साधुः वर्तते। परन्तु तत्र सन्ति केचन पूर्वपक्षाः उत्तरपक्षाश्च। सर्वेषामपि पूर्वपक्षाणाम् अत्र अस्माभिः अवधानेन श्रवणं कर्तव्यं। ततः परम् उत्तरपक्षत्वेन तेषां पूर्वपक्षाणाम् अस्माभिः निरासः अर्थात् प्रत्याख्यानम् अर्थात् खण्डनम् अस्माभिः सप्रमाणं कर्तव्यं वर्तते। अपि च खण्डनमण्डनविषये तु मया पूर्वमपि उक्तं। खण्डनमण्डनशैली अस्माकं प्राचीनशैली वर्तते। तत्र तत्त्वबोधार्थं खण्डनमण्डनं शैल्या भाव्यमेव। परन्तु शास्त्रगतखण्डनमण्डनशैलीद्वारा तत्र कदापि अन्तर्विरोधः नोत्पद्येत तादृशी अपि अस्माभिः बुद्धिः कर्तव्या। आम्, तत्र पूर्वपक्षः यदि साक्षात् अधर्मः अस्ति, एतत् व्याकरणे एकः पक्षः, लोके अपि यथा कञ्चन विषयं वदति तस्य विषयान्तरेण वयं खण्डनं कुर्मः, तर्हि सः तेन पूर्वपक्षेण यदि लोकस्य अनिष्टता यदि न जायमाना वर्तते तर्हि तस्य मूलनाशाय अस्माभिः प्रयत्नः कर्तव्यः, नूनं कर्तव्यः। परन्तु यदि सामान्येन सः लोकनाशकः पूर्वपक्षः नास्ति तर्हि तस्य प्रीत्या आदरेण च तस्य उत्तरपक्षत्वेन अस्माभिः समाधानं कर्तव्यं। परन्तु अयं नियमः सर्वत्र न
न प्रवर्तते। क्वचित् खण्डनं कीदृशम् अपेक्षितं, तत्र प्रायोगिकप्रक्रियात्मकं खण्डनम् अपेक्षितं। नाम यथा कोऽपि वदति लोके नैव मम मतं सुदृढमस्ति, अत्र एषा भूमिः मदीया एव अस्ति, अत्र कारणानि इमानि सन्ति, अत्र एषः पूर्वपक्षः अस्ति, अतः इदमेव अङ्गीकर्तव्यं। सः अधर्ममार्गेण तत्र आक्रमणं कर्तुम् इच्छति, अतः तस्य तु मारणमेव तत्र वरं। परन्तु शास्त्रीयं खण्डनं मण्डनं किञ्चित् भिन्नम्। अत्र अस्माभिः पूर्वपक्षः तत्त्वबोधाय उपस्थाप्यते, अतः तत्त्वबोधः यथा स्यात् तदर्थम् एव अत्र पूर्वपक्षः स्थाप्यते। ततः उत्तरपक्षत्वेन तत्र सम्यक् चिन्तनं विधाय तस्य निरासः क्रियते। अस्तु, इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतन अस्य पाठस्य च तावत् अत्रैव उपसंहारः क्रियते। अत्र मङ्गलं क्रियते मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च एषः तत्र अच्सन्धिप्रकरणस्य 34 पाठः अपि तत्र सम्पन्नतां गतः।